स्वयंभुवा भूतहितेन भूतले समञ्जसज्ञानविभूतिचक्षुषा विराजितं येन विधुन्वता तमः क्षपाकरेणेव गुणोत्करैः करैः प्रजापतिर्यः प्रथमं जिजीविषु शशास कृष्यादिषु कर्मसु प्रजाः प्रबुद्धतत्त्वः पुनरद्भुतोदयो ममत्वतो निर्विविधे विदाम्बरः विहाय यः सागरवारिवाससं वधूमिवेमां वसुधावसुंसतीं मुमुक्षुरिक्ष्वाकुकुलादिरात्मवान् प्रभुः प्रभव्राजसहिष्णुरच्युतः स्वदोषमूलं स्वसमाधितेजसा निनाय यो निर्दयभस्मसात्क्रियां जगादतत्त्वं जगतेऽर्थिनेञ्जसा बभूव च ब्रह्मपदामृतेश्वरः स विश्वचक्षुर्वृषभोर्चितः सतां समग्रविद्यात्मवपुर्निरञ्जनः पुनातु चेतो मम नाभिनन्दनो जिनोजितक्षुल्लकवादिशासनः यस्य प्रभावात् त्रिदिवच्युतस्य क्रीडा स्वपिक्षीवमुखारविन्दः अजेयशक्तिर्भुवि बन्धुवर्गश्चकार नामाजित इत्यवन्द्यम् अद्यापि यस्याजितशासनस्य सतां प्रणेतुः प्रतिमङ्गलार्थं प्रगृह्यते नाम परं पवित्रं स्वसिद्धिकामेन जनेन लोके यः प्रादुरासीत् प्रभुशक्तिभूम्ना भव्याशयालीनकलङ्कशान्ते महामुनिर्मुक्तघनोपदेहो यथारविन्दाभ्युदयाय भास्वान् येन प्रणीतं पृथुधर्मतीर्थं ज्येष्ठं जनाः प्राप्य जयन्ति दुःखं गाङ्गं हृदं चन्दनपङ्कशीतं गजप्रवेका इव घर्मतप्ताः सब्रह्मनिष्ठः सममित्रशत्रुर्विद्याविनिर्वान्तकषायदोषः लब्धात्मलक्ष्मी रजितो जितात्मा जिनश्रियं मे भगवान् विधत्ताम् त्वंशम्भवः सम्भवतर्षरोगैः सन्तप्यमानस्य जनस्य लोके आसीरिहाकस्मिक एव वैद्यो यथा नाथ रुजां प्रशान्ते अनित्यमत्राणमहं क्रियाभिः प्रसक्तमिथ्याध्यवसाय दोषम् इदं जगज्जन्मजरान्तकार्तं निरञ्जनान् शान्तिमजीगमस्त्वं शतहृदोन्मेषचलन् हि सौख्यं तृष्णामयाप्यायनमात्रहेतुः तृष्णाभिवृद्धिश्च तपत्यजस्रं तापस्तदायासयतीत्यवादीः बन्धश्च मोक्षश्च तयोश्च हेतु बद्धश्च मुक्तश्च फलं च मुक्तेः स्याद्वादिनो नाथ तवैव युक्तं नैकान्तदृष्टेस्त्वमतोऽसि शास्ता शक्रोऽप्यशक्तस्तव पुण्यकीर्तेः स्तुत्यां प्रवृत्तः किमु मादृशोऽज्ञः तथापि भक्त्या स्तुतपादपद्मो ममार्यदेयाः शिवतातिमुच्चैः गुणाभिनन्दादभिनन्दनो भवान् दयावधूं क्षान्तिसखीमशिश्रियत् समाधितन्त्रस्तदुपोपपत्तये द्वयेन नैर्ग्रन्थ्यगुणेन चायुजत् अचेतने तत्कृतबन्धजेऽपि च ममेदमित्याभिनिवेशिकग्रहात् प्रभङ्गुरे स्थावरनिश्चयेन च क्षतं जगत्तत्त्वमजिग्रहद्भवान् क्षुदादिदुःखप्रतिकारतः स्थितिर्न चेन्द्रियार्थप्रतिबन्धकः
प्रभवाल्पसौख्यतः ततो गुणो नास्ति च देहिनो ऋतीदमित्थं भगवान् व्यजिज्ञपत् जनोति लोलोऽप्यनुबन्धदोषतो भयाद् कार्येष्विह न प्रवर्तते इहाप्यमुत्राप्यनुबन्धदोषवित् कथं सुखे संसजतीति चाब्रवीत् स चानुबन्धोऽस्य जनस्य तापकृत् तृषोऽभिवृद्धिः सुखतो न च स्थितिः इति प्रभो लोकहितं यतो मतं ततो भवानेव गतिः सतां मतः अन्वर्थसंज्ञः सुमतिर्मुनिस्त्वं स्वयं मतं येन सुयुक्तिनीतं यतश्च शेषेषु मतेषु नास्ति सर्वक्रियाकारकतत्त्वसिद्धिः अनेकमेकं च तदेव तत्त्वं भेदान्वयज्ञानमिदं हि सत्यम् मृषोपचारोऽन्यतरस्य लोपे तच्छेषलोपोऽपि ततोऽनुपाख्यं सतः कथञ्चित् तदसत्त्वशक्तिः खेनास्ति पुष्पं तरुषु प्रसिद्धं सर्वस्वभावच्युतमप्रमाणं स्ववाग्विरुद्धं तव दृष्टितोऽन्यत् न सर्वथा नित्यमुदेत्यपैति न च क्रियाकारकमत्र युक्तं नैवासतो जन्म सतो न नाशो दीपस्तमः पुद्गलभावतोऽस्ति विधिर्निषेधश्च कथञ्चिदिष्टौ विवक्षया मुख्यगुणव्यवस्था इति प्रणीतिः सुमतेस्तवेयं मतिप्रवेकः स्तुवतोऽस्तु नाथ पद्मप्रभः पद्मपलाशलेश्यः पद्मालयालिङ्गितचारुमूर्तिः बभौ भवान् भव्यपरोपयोरुहाणां पद्माकराणामिव पद्मबन्धुः बभार पद्माञ्च सरस्वतीञ्च भवान् पुरस्तात् प्रतिमुक्तिलक्ष्म्याः सरस्वतीमेव समग्रशोभां सर्वज्ञलक्ष्मीं ज्वलितां विमुक्तः शरीररश्मिप्रसरः प्रभोस्ते बालार्करश्मिच्छविरालिलेप नरामराकीर्णसभां प्रभावत् शैलस्य पद्माभमणेः स्वसानुं नभस्थलं पल्लवयन्निवत्वन् सहस्रपत्राम्बुजगर्भचारैः पादाम्बुजैः पातितमारदर्पो भूमौ प्रजानां विजहर्थभूत्यै गुणाम्बुधेर्विप्रुषमप्यजस्रन् नाखण्डलहस्तोतुमलन्तवर्षेः प्रागेव मादृक्यमुतातिभक्तिर्मां बालमालापयतीदमित्थम् स्वास्थ्यं यदात्यन्तिकमेष पुंसां स्वार्थो न भोगः परिभङ्गुरात्मा त्रिषोऽनुषङ्गान्न च तापशान्ति ऋतीदमाख्यद् भगवान् सुपार्श्वः अजङ्गमञ्जङ्गमनीययन्त्रं यथा तथा जीवधृतं शरीरं बीभत्सुपूतिक्षयितापकञ्च स्नेहो वृथात्रेति हितं त्वमाख्यः अलङ्घ्यशक्तिर्भवितव्यतेयं हेतुद्वयाविष्कृतकार्यलिङ्गा अनीश्वरो जन्तुरहं क्रियार्थः संहत्य कार्येष्विति साध्ववादीः बिभेति मृत्योर्न ततोऽस्ति मोक्षो नित्यं शिवं वाञ्छति नास्य लाभः तथापि बालो भयकामवश्यो वृथा स्वयं तप्यत इत्यवादीः
सर्वस्य तत्त्वस्य भवान् प्रमाता मातेव बालस्य हितानुशास्ता गुणावलोकस्य जनस्य नेता मयापि भक्त्या परिणूयसेद्य चन्द्रप्रभं चन्द्रमरीचिगौरं चन्द्रं द्वितीयं जगतीव कान्तं वन्देऽभिवन्द्यं महतामृषीन्द्रं जिनञ्जितस्वान्तकषायबन्धम् यस्याङ्गलक्ष्मी परिवेशभिन्नं तमस्तमूरेरिव रश्मिभिन्नं ननाशबाह्यं बहुमानसञ्च ध्यानप्रदीपातिशयेन भिन्नं स्वपक्षसंस्थित्य वाक्सिंहनादैर्विमदा बभूवुः प्रवादिनो यस्य मदार्द्रगण्डा गजा यथा केसनो निनादैः यः सर्वलोके परमेष्ठितायाः पदं बभूवाद्भुतकर्मतेजाः अनन्तधामाक्षरविश्वचक्षुः समन्तदुःखक्षयशासनश्च सचन्द्रमा भव्यकुमुद्वतीनां विपन्नदोषाभ्रकलङ्कलेपः व्याकोशवाङ्मन्यायमयूखमालः भूयात् पवित्रो भगवान् मनो मे एकान्तदृष्टिप्रतिषेधितत्वं प्रमाणसिद्धं तदतत्स्वभावं त्वया प्रणीतं सुविधे स्वधाम्ना नैतत्समालीढपदं त्वदन्यैः तदेव च स्यान्न तदेव च स्यात् तथा प्रतीतेस्तव तत्कथञ्चित् नात्यन्तमन्यत्वमनन्यता च विधेर्निषेधस्य च शून्यदोषात् नित्यं तदेवेदमिति प्रतीतेर्न नित्यमन्यत् प्रतिपत्तिसिद्धिः न तद्विरुद्धं बहिरन्तरङ्ग निमित्तनैमित्तिकयोगतस्ते अनेकमेकं च पदस्य वाच्यं वृक्षा इति प्रत्ययवत् प्रकृत्या आकाङ्क्षिणः स्यादिति वै निपातो गुणानपेक्षे नियमेपवादः गुणप्रधानार्थमिदं हि वाक्यं जिनस्य ते तद्विषतामपथ्यं ततोऽभिवन्द्यं जगदीश्वराणां ममापि साधोस्तव पादपद्मम् न शीतलाश्चन्दनचन्द्ररश्मयो न गाङ्गमम्भो न च हारयष्टयः यथा मुनेस्ते नघवाक्यरश्मयः क्षमाम्बुगर्भाः शिशिरा विपश्चितां सुखाभिलाषा नलदाः मूर्छितं मनो निजञ्ज्ञानमयामृताम्बुभिः व्यदिद्यपस्त्वं विशदाः मोहितं यथा विषग्मन्त्रगुणैः स्वविग्रहं स्वजीविते कामसुखे च तृष्णया दिवा समार्ता निशिशेरते प्रजाः त्वमार्यनक्तं दिवमप्रमत्तवा न जागरेवात्मविशुद्धवर्त्मनि अपत्यवित्तोत्तरलोकतृष्णया तपस्विनः केचन कर्म कुर्वते भवान् पुनर्जन्म जराजिहासया त्रयीं प्रवृत्तिं समधीरवारुणत् त्वमुत्तमज्योतिरजः क्व निर्वृतः क्व ते परे बुद्धिलवोद्धवक्षताः ततः स्वनिःश्रेयसभावनापरैर्बुधप्रवेकैर्जिनशीतलेड्यसे।
श्रेयाञ्जिनः श्रेयसि वर्त्मनीमाः श्रेयः प्रजाः शासदजेयवाक्यः भवांश्चकासे भुवनत्रयेऽस्मिन् नेको यथावीतघनो विवस्वान् विधिर्विषक्तप्रतिषेधरूपः प्रमाणमत्रान्यतरत्प्रधानम् गुणो परो मुख्यनियामहेतुर्नयः सदृष्टान्तसमर्थनस्ते विवक्षितो मुख्य इतीश्यतेऽन्यो गुणो विवक्षो न निरात्मकस्ते तथारिमित्रान्नुभयादिशक्तिर्द्वयावधिः कार्यकरं हि वस्तु दृष्टान्तसिद्धा उभयोर्विवादे साध्यं प्रसिद्ध्येन तु तादृगस्ति यत्सर्वथैकान्तनियामि दृष्टं त्वदीयदृष्टिर्विभवत्यशेषे एकान्तदृष्टिप्रतिषेधसिद्धिर्न्यायेषुभिर्मोहरिपुन्निरस्य असि स्म कैवल्यविभूतिसम्राट् ततस्त्वमर्हन्नसि मेस्तवार्हन् शिवासु पूज्यो हृदयक्रियासु त्वं वा सुपूज्यस्त्रिदशेन्द्रपूज्यः मयापि पूज्योऽल्पधिया मुनीन्द्र दीपार्चिषा किं तपनो न पूज्यः न पूजयार्थस्त्वयि वीतरागे न निन्दयानाथ विवान्तवैरे तथापि ते पुण्यगुणस्मृतिर्नः पुनातु चित्तं दुरिताञ्जनेभ्यः पूज्यञ्जिनं त्वार्चयतो जनस्य सावद्यलेषु बहुपुण्यराशौ दोषाय नालङ्कणिकाविशस्य न दूषिका शीतशिवाम्बुराशौ यद्वस्तु बाह्यं गुणदोषसूतेर्निमित्तमभ्यन्तरमूलहेतुः अध्यात्मवृत्तस्य तदङ्गभूतमभ्यन्तरं केवलमप्यलन्ते बाह्येतरोपाधिसमग्रतेयं कार्येषु ते द्रव्यगतस्वभावः नैवान्यथा मोक्षविधिश्च पुंसां तेनाभिवन्द्यस्त्वमृषिर्बुधानाम् य एव नित्यक्षणिकादयो नया मिथोनपेक्षाः स्वपरप्रणाशिनः तैव तत्त्वं विमलस्य ते मुनेः परस्परेक्षाः स्वपरोपकारिणः यथैकशः कारकमर्थसिद्धये समीक्ष्य शेषं स्वसहायकारकं तथैव सामान्यविशेषमातृका नयास्तवेष्टा गुणमुख्यकल्पतः परस्परेक्षान्वयभेदलिङ्गतः प्रसिद्धसामान्यविशेषयोस्तव समग्रतास्तस्वपरावभासकं यथा प्रमाणं भुवि बुद्धिलक्षणं विशेष्यवाच्यस्य विशेषणं वचो यतो विशेष्यं विनियम्यते च यत् तयोश्च सामान्यमतिप्रसज्यते विवक्षितात् स्यादिति तेन्यवर्जनं नयास्तव स्यात् पदसत्यलाञ्छिता रसोपविद्धा इव लोहधातवः भवन्त्यभिप्रेतगुणायतस्ततो भवन्तमार्याः प्रणता हितैषिणः अनन्तदोषाशयविग्रहो ग्रहो विषङ्गवान्मोहचमयश्चिरं हृदि यतो जितस्तत्त्वरुचौ प्रसीदता त्वया ततो भूर्भगवानन्तजित्
कषायनान्नान् द्विषतां प्रमाथिना मशेषयन्नाम भवान् शेषवित् विशोषणं मन्मथ दुर्मदामयं समाधिभैषज्यगुणैर्वलीनयत् परिश्रमाम्बुर्भयवीचिमालिनी त्वया स्वतृष्णा सरिदार्यशोषिता असङ्गधर्मार्कगभस्तितेजसा परन्ततो निर्वृतिधाम तावकम् सुहृत् त्वयि श्रीसुभगत्वमश्नुते द्विषंस्त्वयि प्रत्ययवत् प्रलीयते भवानुदासीनतमस्तयोरपि प्रभो परञ्चित्रमिदं तवेहितं त्वमीदृशस्तादृशैत्ययं मम प्रलापलेशोऽल्पमतेर्महामुने अशेषमाहात्म्यमनीरयन्नपि शिवाय संस्पर्शैवामृताम्बुधेः धर्मतीर्थमनघं प्रवर्तयन् धर्म इत्यनुमतः सतां भवान् कर्मकक्षमदहत्तपोऽग्निभिः शर्म शाश्वतमवाप शङ्करः देवमानवनिकाय सत्तमयि रेजिषे परिवृतो वृतो बुधैः तारका परिवृतोऽति पुष्कलो व्योमनीव शशलाञ्छनो मलः प्रातिहार्यविभवैः परिष्कृतो देहतोऽपि विरतो भवान् भू मोक्षमार्गमशिषन्नरामरान् नापि शासनफलैषणातुरः कायवाक्यमनसां प्रवृत्तयो नाभवंस्तव मुनेश्चिकीर्षया नासमीक्ष्य भवतः प्रवृत्तयो धीरतावकमचिन्त्यमीहितं मानुषीं प्रकृतिमभ्यतीतवान् देवतास्वपि च देवता यतः तेन नाथ परमासि देवता श्रेयसे जिनवृषप्रसीद नः विधाय रक्षां परतः प्रजानां राजा चिरञ्यो प्रतिमप्रतापः व्यधात् पुरस्तात् स्वतैव शान्तिर्मुनिर्दयामूर्तिरिवाघशान्तिं चक्रेण यः शत्रुभयङ्करेण जित्वा नृपः सर्वनरेन्द्रचक्रं समाधिचक्रेण पुनर्जिगाय महोदयो दुर्जयमोहचक्रं राजश्रिया राजसुराजसिंहो रराजयुराजसुभोगतन्त्रः आर्हन्त्यलक्ष्म्या पुनरात्मतन्त्रो देवासुरोदारसभेरराज यस्मिन्नभूद्राजनिराजचक्रं मुनोदयादीधितिधर्मचक्रं पूज्ये मुहुः प्राञ्जलिदेवचक्रं ध्यानोन्मुखे ध्वंसिकृतान्तचक्रं स्वदोषशान्त्या विहितात्मशान्तिः शान्तेर्विधाता शरणं गतानां भूयाद्भवक्लेशभयोपशान्त्यै शान्तिर्जिनो मे भगवान् शरण्यः कुन्थुप्रभृत्यखिलसत्त्वदयैकतानः कुन्थुर्जिनो ज्वरजरामरणोपशान्ते तन्धर्मचक्रमिह वर्तयसे स्म भूत्यै भूत्वा पुरा क्षितिपतीश्वरचक्रपाणिः तृष्णार्चिषः परिदहन्ति न शान्तिरासा मिष्टेन्द्रियार्थविभवैः परिवृद्धिरेव स्थित्यैव कायपरितापहरन्निमित्त
नित्यात्मवान् विषयसौख्यपराङ्मुखो भूत् बाह्यं तपः परमदुश्चरमाचरन्स्त्व माध्यात्मिकस्य तपसः परिबृंहणार्थं ध्यानन्निरस्य कलुषद्वयमुत्तरस्मिन् ध्यानद्वये ववृतिशेतिशयोपपन्ने हुत्वा स्वकर्मकटुकप्रकृतिश्चतस्रो रत्नत्रयातिशयतेजसि जातवीर्यः बभ्राजशे सकलवेदविधेर्विनेता व्यभ्रे यथा वियति दीप्तरुचिर्विवस्वान् यस्मान्मुनीन्द्र तव लोकपितामहाद्या विद्या विभूतिकर्णिकामपि नाप्नुवन्ति तस्माद्भवन्तमजमप्रतिमेयमार्याः स्तुत्यं स्तुवन्ति सुधियः स्वहितैकतानाः गुणस्तोकं सदुल्लङ्घ्य तद्बहुत्वकथास्तुतिः आनन्त्यात्ते गुणा वक्तुमशक्यास्त्वयि सा कथम् तथापि ते मुनीन्द्रस्य यतो नामापि कीर्तितं पुनातिपुण्यकीर्तेरस्ततो ब्रूयाम किञ्चन लक्ष्मीविभव सर्वस्वं मुमुक्षोश्चक्रलाञ्छनं साम्राज्यं सार्वभौमन्ते जरतृणमिवाभवत् तव रूपस्य सौन्दर्यं दृष्ट्वा तृप्तिमनापिवान् द्वक्षः शक्रः सहस्राक्षो बभूव बहुविस्मयः मोहरूपो रिपुः पापः कषायभटसाधनः दृष्टिसम्पदुपेक्षास्त्रैस्तया धीरपराजितः कन्दर्पस्योद्धरो दर्पस्त्रैलोक्यविजयार्जितः ह्रेपयामास तन्धीरे त्वयि प्रतिहतोदयः आयत्याञ्च तदा त्वे च दुःखयोनिर्दुरुत्तरा तृष्णानदी त्वयोत्तीर्णा विद्या नावाविविक्तया अन्तकः क्रन्दको नृणां जन्मज्वरसखा सदा त्वामन्तकान्तकं प्राप्य व्यावृत्तः कामकारतः भूषावेशायुधत्यागे विद्यादमदया परं रूपमेव तवाचष्टे धीर्दोषविनिग्रहं समन्ततोङ्गभासान्ते परिवेशेण भूयसा तमोबाह्यमपाकीर्ण मध्यात्मध्यानतेजसा सर्वज्ञज्योतिषोद्भूतस्तावको महिमोदयः तन्न कुर्यात् प्रणम्रन्ते सत्त्वन्नाथ सचेतनं तव वागमृतं श्रीमत् सर्वभाषास्वभावकं प्रीणयत्यमृतं यद्वत् प्राणिनो व्यापि संसदि अनेकान्तात्मदृष्टिस्ते सती शून्यो विपर्ययः ततः सर्वं मृषोक्तं स्यात् तदयुक्तं स्वघाततः ये परस्खलितोन्निद्राः स्वदोषेभ निमीलिनः तपस्विनस्ते किं कुर्यो रपात्रं त्वन्मतश्रियः ते तन्स्वघातिनं दोषं शमीकर्तुमनीश्वराः त्वद्विषः स्वहनोबालास्तत्त्वा वक्तव्यतां श्रिताः सदैकनित्यवक्तव्यास्तद्विपक्षाश्च ये नयाः सर्वथेति प्रदुष्यन्ति पुष्यन्ति स्यादिति हते सर्वथा नियमत्यागी यथा दृष्टमपेक्षकः स्याच्छब्दस्तावके न्याये नान्येषामात्मविद्विषाम् अनेकान्तोऽप्यनेकान्तः प्रमाणनयसाधनः अनेकान्तः प्रमाणात्ते तदेकान्तोऽर्पितान्नयात् इति निरुपमयुक्तिशासनः प्रियहितयोगगुणानुशासनः अरजिनदमतीर्थनायकस्
त्वमिव सतां प्रतबोधनायकः मतिगुणविभवानुरूपतस्त्वयि वरदागमदृष्टिरूपतः गुणकृशमपि किञ्चनोदितं मम भवताद्दुरितासनोदितम्। यस्य महर्षिः सकलपदार्थप्रत्यवबोधः समजनि साक्षात् सामरमर्त्यं जगदपि सर्वं प्राञ्जलिभूत्वा प्रणिपतति स्म। यस्य च मूर्तिः कनकमयीव स्वस्फुरदाभाकृतपरिवेशा वागपि तत्त्वं कथयितु कामा स्यात्पदपूर्वा रमयति साधु। यस्य पुरस्ताद्विगलितमाना न प्रतितीर्थ्या भुवि विवदन्ति भूरपि रम्या प्रतिपदमासी जातविकोशाम्बुजमृदुहासा। यस्य समन्ताज्जिनशिशिरांशोः शिष्यकसादुग्रहविभवोऽभूत् तीर्थमपि स्वञ्जननसमुद्रत्रासितसत्त्वोत्तरणपथोग्रं। यस्य च शुक्लं परमतपोऽग्निर्ध्यानमनन्तं दुरितमधाक्षीत् तञ्जिनसिंहं कृतकरणीयं मल्लिमशल्यं शरणमितोऽस्मि। अधिगतमुनिसुव्रतस्थितिर्मुनिवृषभो मुनिसुव्रतो नगः मुनिपरिषद्निर्भवो भवा नुडुपरिषत्परिवीतसोमवत् परिणतशिखिकण्ठरागया कृतमदनिग्रहविग्रहाभया तव जिनतपसः प्रसूतया ग्रहपरिवेशरुचैव शोभितं शशिरुचिशुचिशुक्ललोहितं सुरविरतरं विरजो निजं वपुः। तव शिवमतिविस्मयं यते यदपि च वाङ्मनसि यमीहितं स्थितिजनननिरोधलक्षणं चरमचरं च जगत्प्रतिक्षणम् इति जिनसकलज्ञलाञ्छनं वचनमिदं वदतां वरस्य ते दुरितमलकलङ्कमष्टकं निरुपमयोगबलेन निर्दहन्। अभवदभवसौख्यवान् भवान् भवतु ममापि भवोपशान्तये। स्तुतिः स्तोतु साधु कुशलपरिणामाय सतदा भवेन्मा वा स्तुत्यः फलमपि ततस्तस्य च सतः। किमेवं स्वाधीन्यात् जगति सुलभेशायसपथे स्तुयान्नत्वा विद्वान् सततमभिपूज्यन्नमि जिनं त्वया धीमन् ब्रह्म प्रणिधि मनसा जन्मनिगलं समूलं निर्भिन्नं त्वमसि विदुषां मोक्षपदवी। त्वयि ज्ञानज्योतिर्विभवकिरणैर्भाति भगवन् न भुवन् खद्योता इव शुचिर्वावन्यमतयः विधेयं वार्यं चानुभयमुभयं मिश्रमपि तत् विशेषैः प्रत्येकं नियमविषयैश्चापरिमितैः सदान्योन्यापेक्षैः सकलभुवनज्येष्ठगुरुणा त्वया गीतं तत्त्वं बहुनय विवक्षेतरवशात् अहिंसा भूतानां जगति विदितं ब्रह्म परमं न सा तत्रारम्भोऽस्त्यणुरपि च यत्राश्रमविधौ ततस्तत्सिद्ध्यर्थं परमकरुणो ग्रन्थमुभयं भवानेवात्याक्षी न च विकृतवेषोपधिरतः वपुर्भूषावेशव्यवधिरहितं शान्तकरणं यतस्ते सञ्चष्टे स्मरशरविषातङ्कविजयं विना भीमैः शस्त्रैः हृदयामर्षविलयं
ततस्त्वन्निर्मोहः शरणमसिनः शान्तिनिलयः। भगवान् ऋषिः परमयोगदहनहुतकल्मषेन्दनः ज्ञानविपुलकिरणैः सकलं प्रतिबुध्य बुद्धकमलायुतेक्षणः हरिवंशकेतुरनवद्यविनयदमतीर्थनायकः शीलजलधिरभवो विभवस्त्वमरिष्टनेमिजनकुञ्जरोजरः त्रिदशेन्द्रमौलिमणिरत्नकिरणविसरोपचुम्बितं पादयुगलममलं भवतो विकसत्कुशेशयलदा यदलारुणोदरं नखचन्द्ररश्मिकवचातिरुचिरशिखराङ्गुलिस्थलं स्वार्थनियतमनसः सुधिय प्रणमन्ति मन्त्रमुखरामहर्षय द्युतिमद्रथाङ्गरविबिम्बकिरणजटिलांशुमण्डलः नीलजलजदलराशिवपुः सह बन्धुभिर्गरुडकेतुरीश्वरः हलभृच्यते स्वजनभक्तिमुदितहृदयौ जनेश्वरौ धर्मविनयरसिकौ सुतराञ्चरणारविन्दयुगलं प्रणेमतुः ककुदम्बुवः खचरयोषिदुषितशिखरैरलङ्कृतः मेघपटलपरिवीततटस्तव लक्षणानि लिखितानि वज्रिणा वहतीति तीर्थमृषिभिश्च सततमभिगम्य तेद्य च प्रीतिविततहृदयैः परितो वृषमूर्जयन्त इति विश्रुतोचरः बहिरन्तरप्युभयथा च कर्णमविघाति नार्थकृत् नाथयुगपदखिलं च सदा त्वमिदं तलामलकवद्विवेदिथ अतएव ते बुधनुतस्य चरितगुणमद्भुतोदयं न्यायविहितमवधार्य जिने त्वयि सुप्रसन्नमनसः स्थिता वयम् तमालनीलैः सदनुस्तडिद्गुणैः प्रकीर्णभीमा शनिवायुवृष्टिभिः बलाहकैर्वैरिवशैरुपद्रुतो महामनायो न चचालयो गतः बृहत्फणामण्डलमण्डपेनयन् स्फुरत्तडित्पिङ्गरचोपसर्गिणं जुगूहनागोदरणोधराधनं विरागसन्ध्यातडिदम्बुदो यथा सयोगनिस्त्रिंशातधारया निशात्यो दुर्जयमोहविद्विषम् अवापदार्हन्त्यमचिन्त्यमद्भुतं त्रिलोकपूजातिशयास्पदं पदं यमीश्वरं वीक्ष्य विधूतकल्मषं तपोधनास्तेऽपि तथा बुभूषवः वनौकसः स्वश्रमबन्ध्यबुद्धयः शमोपदेशं शरणं प्रपेदिरे ससत्यविद्यातपसां प्रणायकः समग्रधीरुग्रकुलाम्बरांशुमान् मया सदा पार्श्वजिनः प्रणम्यते विलीनमिथ्यापथदृष्टिविभ्रमः कीर्त्या भुवि भासितया वीरत्वं गुणसमुच्छ्रया भासितया भासोरुसभासितया सोमैव व्योम्निकुन्दशोभासितया तव जिनशासनविभवो जयति कलावपि गुणानुशासनविभवः दोषकशासनविभवः स्तुवन्ति चैनं प्रभाकृशासनविभवः अनवद्यः स्याद्वादस्तव दृष्टेष्टाविरोधतः स्याद्वादः इतरो न स्याद्वादो द्वितयविरोधान्मुनीश्वरा स्याद्वादः त्वमसि सुरासुरमहितो ग्रन्थिकसत्त्वाशयप्रणामामहितः लोकत्रयपरमहितो नावरणज्योतिरुज्ज्वलद्धामहितः सभ्यानामभिरुचितं दधासि गुणभूषणं सियाचारुचितं मग्नं स्वस्यां रुचिरं जयसि च मृगलाञ्छनं स्वकान्त्यारुचितं तञ्जिनगतमदमायस्तव भावानां मुमुक्षुकामदमायः श्रेयान् श्रीमदमायस्त्वया समादेशि सप्रयामदमाय गिरिभित्यवदानवतः श्रीमतैव दन्तिनः स्रवद्दानवतः तव शमवादानवतो गतं जितमपगतप्रमादानवतः बहुगुणसम्पदसकलं
परमतमपि मधुरवचनविन्यासकलं नयभक्तिवतं सकलं तव देवमतं समन्तभद्रं सकलम् इति श्रीमत्स्वयम्भूस्तोत्रं समाप्तम्।